अस्य श्री श्री कृष्णगोपालसहस्रनामस्तोत्र महामंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकम् श्री कृष्ण चंद्र भक्ति फल प्राप्तये श्री कृष्ण गोपाल सहस्रनाम स्तोत्र जपे विनियोगः प्रकारांतरम् ओम ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीरकम् श्री राधा प्रियं परं ब्रह्मेति मंत्रः धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः ॐ नारद ऋषये नमः श्री गोपाल कृष्ण देवतायै नमः ध्यानम् कस्तूरी तिलकम् ललाटफलके वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकम् करतले वेणुम् करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् च कलयन् कण्ठे च मुक्तावलिम् गोपस्त्री परिवेष्टितो विजयते गोपाल चूडामणिः ॐ श्री गोपालो महीपालो वेद वेदांग पारगः कृष्णः कमलपत्राक्षः पुंडरीकः सनातनः ॐ श्री गोपालो महीपालो वेद वेदांग सारगः कृष्णः कमलपत्राक्षः पुंडरीक सनातनः गोपतिर्भूपतिस्यास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मश्चो भीमः हुः भर्ता हर्ता वाराह मूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेशो महाचन्द्रः सर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकसुभावः दुर्वासः कपिलो भौमसिन्धुस्सागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रः
गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामवरप्रदः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारकृपाकारः कोकिलस्वरभूषणः रामो नीलाम्बरो देवो हली द्विवदमर्दनः सहस्राक्षपुरी भेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो धरावतिरुदारधी श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः बृन्दापतिः कुलं ग्रामी धाम ब्रह्मसनातनः रेवतीरमणो रामः प्रियश्चञ्चललोचनः रामायणशरीरश्च रामो रामः श्रियः पतिः सर्वदस्यर्वरी सर्वः सर्वत्र सुभदायकः राधा राधयिता राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोकनतत्परः राधावशीकरो राधाहृदयाम्बोजषट्पदः राधालिङ्गनसम्मोदो राधानर्तनकौतुकः राधा सङ्गातसम्प्रीति राधाकामफलप्रदः बृन्दापतिः कोकनिधिः कोकशोकविनाशनः चन्द्रापतिः चन्द्रपतिः चण्डकोदण्डभञ्जनः रामो दाशरथीरामो भृगुवंशसमुद्भवः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोकान्धभञ्जनः वृषभानुभवो भावी काश्यपिः करुणानिधिः कोलाहलो हलो हाली हली हलधरप्रियः राधामुखाब्जमार्ताण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः
रोहिणी हृदयानंदी वसुदेवात्मजो बलि नीलांबरो रौहिणीयो जदासंधवधोमलः नागोजवांभो विरुदो वीरः वरदो बली गोपदो विजयी विद्वान् सिपिविष्ट सनातनः परशुरामवचो ग्राही वरग्राही शृगालकाय धमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावासतत्त्वज्ञो हुतासनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः सरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्षो रक्षो वंशविनाशकः वामनो वामनी भूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमनार्जुनमुक्तिदः उलूखली महामानो दामबद्धा त्वयी शमी भक्तानुकारी भगवान् केशवः अचलधारकः केशिः मधुहा मोहि वृषासुरविघातकः अघासुरविघाती च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामुखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिदावन्यः चन्द्रकोटिसुशीतलः रविकोटिप्रतीकासो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तश्च महामायी मदोत्कटः ताटकारी सुरत्राता मारी चक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासवान् चन्द्रावलिपतिः कूलः केशिकंसवधोवरः माधवो मधुहा माध्वी माध्विको माधवी विभुः मुञ्जाटवी गाहमानो धेनुकारिदशात्मजः
वंशीवट विहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्करः तृणावर्तकृपाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावदनाब्जवधूकटः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडा कमलसन्दोः गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रञ्जी रञ्जमहीरुहः कामः कामारिभक्तश्च पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालामुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः वृषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मरुद्रो हि भूषितः गणानां ताणकर्ता च गणेशो ग्रहिणो ग्रही गणाश्रयो गणाध्यक्षो क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामनाः यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदो धामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फल्गुनसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियंकरः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भावो भामको भ्रामको हरिः सरलस्यास्वतो वीरो यदुवंशशिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामसो भाड्यो जालधरविनाशनः सूरः सूर्यो मृकुण्डुश्च भास्वरो विश्वपूजितः रविस्तमोः वह्निश्च बाडबो बडबानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृङ्गनाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोमतिः गङ्गा च यमुनारूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी
गंडकी सरयू रजः राजसस्तामसस्सत्त्वी सर्वांगी सर्वलोचनः सुधामयो अमृतमयो योगिना वल्लभशिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्विष्णुस्यचीपतिः वंशी वंशधरो लोपो विलोपो मोघनाशनः रव रामो रवो रामो वलो बालो बलाहकः शिवो रुद्रो नलो नीलो लांचली लांचलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहनी मोहनो मायी महामायो महासुखी वृषो वृषाकपिः कालः कालीदमनकारकः उब्जा भाग्यप्रदो वीरो रजतक्षयकारकः कोमलो वारुणी राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्यसंभोगी शेषनागफणालयः कामश्यामः सुखश्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिहरो नरो नारो नरोत्तमयिषु प्रियः गोपालचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः रोलं बीजः यग्रीवो वानरारिर्वनाश्रयः वनं वने वनाध्यक्षो महावल्यो महामुनिः स्यमन्तकबणिप्राज्ञः विघ्नो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वर्धिष्णुस्तु सुखप्रियः वर्धितो वर्धको वृद्धो बृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणीकरणप्रेमा प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नारायणनरो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भवुकं शुभं शुभात्मकः शुभस्यास्ता प्रशस्तो
மேகநாதஹ. ப்ரஹ்மண்யதேவோ தீனானாம் உத்தாரகரணக்ஷமஹ. கிருஷ்ணஹ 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 கமலபத்ராக்ஷஹ. கிருஷ்ணஹ கமலலோசனஹ. கிருஷ்ணஹ கமலபத்ராக்ஷஹ. கிருஷ்ணஹ கமலலோசனஹ. கிருஷ்ணஹ காமீ சதா கிருஷ்ணஹ சமஸ்த ப்ரிய காரகஹ. நந்தோ நந்தீ மகாநந்தீ மாதீ மாதனகஹ கிளீ. மீலீ ஹிலீ கிலீ கோலீ கோலோ கோலாலயோ புலீ. குகுலீ மாரகீ சாகீ வடஹ பிப்பலகஹ க்ருதீ. ம்லேச்சஹ காலஹர்த்தா ச யசோதா யசயேவச. அச்சுதஹ கேசவோ விஷ்ணுஹ ஹரிசத்யோ ஜனார்தனஹ. ஹம்சோ நாராயணோ நீலோ லீனோ பக்தி பராயணஹ. ஜானகீ வல்லபோ ராமோ விராமோ விஷநாசனஹ. சிம்ஹபானுர்மஹாபானுஹ வீரபானுர்மஹோததிஹ. சமுத்ரோப்திரகூபாரஹ பாராபாரஸ்தரிபதிஹ. கோகுலானந்தகாரீ ச பிரதிஜ்ஞாபரிபாலகஹ. சதா ராமஹ கிருபாராமோ மஹாராமோ தனுர்தரஹ. பர்வதஹ பர்வதாகாரோ கயோகேயோ த்விஜப்ரியஹ. கமலாஸ்வதரோ ராமோ ராமாயண ப்ரவர்த்தகஹ. ஜ்யோர்த்விவோ திவஸோ திவ்யோ பவ்யோ பாகீ பயாவஹ. பார்வதி பாக்யசஹிதோ பர்த்தா லக்ஷ்மீ சஹாயவான். விலாசீ சாஹசீ சர்வீ கர்வீ கர்விதலோசனஹ. சுராரின் லோக தர்மஜ்ஞோ ஜீவனோ ஜீவனாந்தக. யமோயமாரீர்யமனோ யமீயமவிகாதக. வம்சுலீ பாம்சுலீ பாம்சுஹ பாண்டுரர்ஜுனவல்லபஹ. லலிதா சந்திரிகா மாலா மாலீ மாலாம்புஜாஸ்ரயஹ. அம்புஜாக்ஷோ மஹாயக்ஷோ தக்ஷஸ்சிந்தாமணி பிரபுஹ. மணிர்தினமணிச்சைவ கேதாரோ பதரீஸ்ரயஹ. பதரீவனசம்ப்ரீதோ வியாசஹ சத்யவதீ சுதஹ. அமராரி நிகந்தா ச சுதா சிந்து விதூதயஹ. சந்திரோ ரவிஹி சிவசூலி சக்ரீ சைவ கதாதரஹ. ஸ்ரீகர்த்தா ஸ்ரீபதிஹி ஸ்ரீதஹ. ஸ்ரீதேவோ தேவகீசுதஹ. ஸ்ரீபதிஹி புண்டரீகாக்ஷஹ. பத்மநாபோ ஜகத்பதிஹி. ஸ்ரீகர்த்தா
श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परन्धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधव मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीभूतसन्निभः कलाक्षयश्च सर्वज्ञ कमलारूपतत्परः हृषीकेशः पीतवास वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनो विभुः पुराणः पुरुषश्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्रधरः सान्यपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः बृन्दावनचरः सौरिः वेणुवाद्यविशारदः तृणावर्तान्तको भीमसाहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिः नृकेसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञः प्रतर्क्यस्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरस्यान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपति अमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मदसौन्दर्यो जगन्मोहनविग्रहः
मन्दस्मिततनुर्गोपगोपिका परिवेष्टितः पुल्लारविन्दनयनः चाणूरान्ध्रनिषूदनः इन्दीवरदलस्यामो बर्हिबर्हावतंसकः मुरळीनिनद आह्लादो दिव्यबालाम्बरावृतः सुखपोलयुगः शुभ्रो युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुः चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदभण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथ वैभवः गोपनारी प्रियोदान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यभीकरो यदुशेखरः जरासन्दकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्मुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्द नाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्तः प्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापट्टणस्थितः भद्रा सूर्यसुतानाथो लीलामानुष विग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो दुरन्धरः महानुभावः कैवल्यदायको
लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विक विग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणम् सर्वकारणम् गंभीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्षेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सत्यधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तवस्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थरदः सारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्र वरजो वामनो बलिबन्धनः गजेन्द्रवरदस्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगीश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकणातीतः चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिः महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तः सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सव नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलम् व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो
गोपवेशधरो हरिः। कलापकुसुमश्यामः कोमलस्यान्तविग्रहः गोपाङ्गनावृतो अनन्तो बृन्दावनसमाश्रयः। वेणुनादरतः श्रेष्ठो देवानां हितकारकः जलक्रीडा समासक्तो नवनीतस्य तस्करः। गोपालकामिनी जारः चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः। अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रः शेखरो देवशेखरः। विज्ञानज्ञानसन्धानः तेजोरासिज्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दार विग्रहः। भक्तदारिद्र्यशमनो भक्तानां प्रीतिदायकः भक्तादीनमनाः पूज्यो भक्तलोक शिवङ्करः। भक्ताभीष्टप्रदः सर्वभक्तागौघनिकृन्तकः अपारकरुणा सिन्धुः भगवान् भक्ततत्परः। इति श्रीगोपालकृष्णनाम्नां सहस्रवीरितम् इति श्रीराधिकानाथनाम्नां सहस्रमीरितम् स्मरणात् पापराशीनां खण्डनं मृत्युनाशनम्। वैष्णवानां प्रियकरं महादारिद्र्यनाशनं ब्रह्महत्या सुरापानं परस्त्रीगमनं तथा परद्रव्यापकरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसंभवं सहस्रनाम पठनाः सर्वे नश्यन्ति तत्क्षणात्। महादारिद्र्ययुक्तो वै वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां यः पठेद्रातौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमा सुगन्धी पुष्पचन्दनैः पुस्तकं पूजयित्वा च नैवेद्यादिभिरेव च राधाधान्याङ्कितो धीरो वनमाला विभूषितः। शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं चैत्रे कृष्णे च शुक्ले च कुः संक्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहये क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः।
रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च तदसिद्धिः प्रजायते महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मीः समायाति न संशयः त्रैलोक्ये तु महादेवी सुन्दर्यः काममोहिताः मुग्धा स्वयं समायान्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं राजानो वशतां यान्ति किं पुनः क्षुद्रमानुषाः सहस्रनामश्रवणात् पठनात् पूजनात् प्रिये धारणा सर्ववाप्नोति वैष्णवो नात्र संशयः वंशीवटे च व्यवटे तथापि पलके धवा कदम्बपादपतले श्री गोपालस्य सन्निधौ यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरं कृष्णेनोक्तं राधिकायै तया प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितः मया तव वरारोहे प्रोक्तमेतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कदाचन शठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शान्ताय शिष्याय विष्णुभक्तिरताय च गोदानब्रह्मयज्ञादेर्वाजपेयसतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवम् मोहनं स्तम्बनं चैव मारणोच्चाटनादिकं यद्यद्वाञ्छति चित्तेन तत्तत्प्राप्नोति वैष्णवः एकादश्या नरस्नात्वा सुगन्धद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणं ततः प्रारम्भकर्तासौ सर्वं प्राप्नोति मानवः शतावृत्तसहस्रं च यः पठेत् वैष्णवो जनः श्री बृन्दावनचन्द्रस्य प्रसादः सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति
मारीन च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादिभूतयक्षाद्या नश्यन्ते नात्र संशयः श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम् श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम् इति श्रीसम्मोहनतन्त्रे हरगौरीसंवादे श्रीगोपालकृष्णसहस्रनामस्तोत्रं समाप्तम्।